प्रदातारं गणनाथं नमाम्यहम्। एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे। मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे। ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम्। भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम्। यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः। यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम्। सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम्। आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपम्। सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः। दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम्। धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम्। गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम्। भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम्। यत्र यत्र स्मृतो देवो गजाननः कृपानिधिः तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते। इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः। प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम्। एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे। मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे। ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम्। भक्तरक्षाकरं देवं
सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम्। यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेत् नित्यं विघ्ननाशो न संशयः। यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम्। सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम्। आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपम्। सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः। दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम्। धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम्। गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम्। भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम्। यत्र यत्र स्मृतो देवो गजाननः कृपानिधिः तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते। इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः। प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम्। एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे। मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे। ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम्। भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम्। यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेत् नित्यं विघ्ननाशो न संशयः। यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम्। सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम्। आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणा
विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम् धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम् गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम् यत्र यत्र स्मृतो देवो गजाननः कृपानिधिः तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकम् भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम् एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम् भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम् यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम् सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम् आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपं सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम् धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम् गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम् यत्र यत्र स्मृतो देवो
गजानन कृपानिधि तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्याय श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम् एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम् भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम् यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम् सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम् आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपं सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकं धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरं गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकं यत्र यत्र स्मृतो देवो गजाननः कृपानिधि तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्याय श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम् एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे मूषकवाहनं देवं
मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे। ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम्। भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम्। यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः। यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम्। सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम्। आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपम्। सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः। दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम्। धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम्। गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमम् शिवप्रियं शिवानन्दं नमामि गणनायकम्। भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम्। यत्र यत्र स्मृतो देवो गजाननः कृपानिधिः तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते। इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः। प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम्। एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे। मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे। ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम्। भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम्। यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः। यस्य स्मरणमात्रेण
नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम् सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम् आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपं सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकं धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम् गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमं शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम् यत्र यत्र स्मृतो देवो गजाननः कृपानिधिः तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम् एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम् भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम् यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम् सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम् आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपं सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागत
धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम् गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमम् शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम् यत्र यत्र स्मृतो देवो गजाननः कृपानिधि तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्या यः श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकम् भक्तानां विघ्नहर्तारं गणनाथं नमाम्यहम् एकदन्तं महाकायं करुणामृतसागरं सर्वकार्यप्रसिद्ध्यर्थं विनायकमुपास्महे मूषकवाहनं देवं मोदकप्रियभोजनं शुभलाभप्रदातारं गजाननमुपास्महे ज्ञानदीपप्रकाशं तं वेदविद्याविशारदं बुद्धिशक्तिप्रदातारं गणेशं प्रणमाम्यहम् भक्तरक्षाकरं देवं मङ्गलानां च कारणं सर्वसौख्यप्रदातारं वक्रतुण्डं नमाम्यहम् यः पठेद् भक्तिभावेन स्तुतिमेतां गणेशितुः तस्य सिद्धिर्भवेद् नित्यं विघ्ननाशो न संशयः यस्य स्मरणमात्रेण नश्यन्ति विघ्नसञ्चयाः तं गणेशं महावीर्यं भक्त्या नित्यं नमाम्यहम् सृष्टिस्थित्यन्तकर्तारं ब्रह्म विष्णु शिवात्मकं सर्वदेवमयं शान्तं वन्दे देवं गजाननम् आनन्दरूपिणं देवं भक्तचित्तनिवासिनं कल्याणप्रदमव्यग्रं प्रणमामि गणाधिपम् सर्वकार्येषु सिद्धिं च सर्वाभीष्टफलप्रदं सौभाग्यं सुखसम्पत्तिं ददाति यो विनायकः दीनबन्धुं दयासिन्धुं कृपाकटाक्षभाजनं शरणागतपालं तं वन्दे सिद्धिविनायकम् धर्ममार्गप्रदातारं सत्यज्ञानप्रकाशकम् अज्ञानतमसहन्तारं वन्दे देवं गणेश्वरम् गौरीसुतं जगन्नाथं स्कन्दाग्रजमनुत्तमम् शिवप्रियं शिवानन्दं नमामि गणनायकम् भक्तार्तिहरमत्युग्रं सौम्यरूपं मनोहरं प्रेमभक्तिप्रदातारं वन्दे श्रीविघ्नराजकम् यत्र यत्र स्मृतो देवो गजाननः कृपानिधि तत्र तत्र शुभं नित्यं जयलक्ष्मीश्च वर्धते इदं स्तोत्रं पठेन्नित्यं भक्त्या
श्रद्धयान्वितः तस्य सिद्धिर्भवेन्नित्यं गणेशस्य प्रसादतः प्रसन्नवक्त्रं वन्देऽहं सिद्धिबुद्धिप्रदायकं भक्तानां विघ्नहर्तारं गणना